सर्वेषां हार्दं स्वागतं। काशी हिंदू विश्वविद्यालयेन सञ्चाल्यमाने स्वयमित्याख्ये कार्यक्रमे परमलघुमञ्जूषायाः विहङ्गवीक्षणम् इति पाठ्यांशमादाय भवतां परस्तात् उपस्थिताः स्मः। इतः पूर्वं समासार्थनिर्णये केचन विचाराः अस्माभिः उपस्थापिताः आसन्। विशेषतः समासे समुदाय शक्ति वा पृथक पृथक पदानां शक्तिः वा इति काचित् विचारणा तत्र शास्त्रकारेषु प्रवर्तते। विशेषतः वैयाकरणाः समुदाये शक्तिम् अङ्गीकुर्वन्ति, अर्थात् समस्तपदे एकैव शक्तिः भवति इति एकार्थीभाव एव अङ्गीक्रियते वैयाकरणैः। तत्र मीमांसकाः नैयायिकाः प्रभृतयः ते व्यपेक्षावादिनः, ते समासे अवयवीभूतानां पदानां पृथक् पृथक् शक्तिम् अङ्गीकुर्वन्ति। पृथक् पृथक् शक्ति अङ्गीकारे लक्षणया एव सर्वं कार्ये सिद्धे पुनः समुदाये पृथक् शक्तिग्रहणं गौरवाय कल्पते इति तेषाम् आशयः। परन्तु पृथक् शक्ति अंगीकारे समासस्थले सर्वासु वृत्तिषु अपि समुदायशक्तिरेव वैयाकरणानाम् अभिमते। तत्र विशेषतः समासे यदि पृथक् शक्तिः अङ्गीक्रियते तर्हि केचन दोषाः तत्र आपद्यन्ते। तेषां दोषाणां सङ्कलनम् इतः पूर्वम् अस्माभिः कृतं। व्यपेक्षापक्षम् उद्भाव्य ततः तेषां दोषाणां समाधानप्रकारः कः, एकार्थीभावेन कथं ते दोषाः न उत्पद्यन्ते इति अस्माभिः प्रतिपादितमासीत्। अद्य तस्मिन्नेव क्रमे इतोपि व्यपेक्षावादे के दोषाः सम्पद्यन्ते इति तेषां विषये चर्चा भविष्यति। व्यपेक्षावादस्य खण्डनं, व्यपेक्षावादस्वीकारे वस्तुतः शास्त्रे बहुत्र दोषाः सम्पद्यन्ते, अतः व्यपेक्षावादः नाङ्गीकार्यः, पृथक् शक्तिः नाङ्गीकार्याः इति वैयाकरणाः विभिन्नैः उदाहरणैः विभिन्नैः दृष्टान्तैः तत्र एकार्थीभावपक्षमेव समर्थयन्ति। विशेषतः अद्य वयम् उपकुम्भम् अर्धपिप्पलि इत्यादिषु शाब्दबोधः कथं भवति इति तद्विषये किञ्चित् पश्यामः। यतोहि प्राप्तोदकः इत्यत्र तत्र समीपवर्ती शब्दस्य लक्षणायाम् उदकशब्दे एव लक्षणायां ग्राम इत्यस्य अर्थबोधः कृतः आसीत्। तत्र का विप्रतिपत्तिः इति किञ्चित् उपकुम्भम् अर्धपिप्पलि इत्यादिषु कथं विप्रतिपत्तिः भवति इति सः पक्षः अद्य अस्माभिः उपन्यस्यते। ततः राजपुरुषादिशब्देषु लक्षणा इति नैयायिकैः उच्यते। राजशब्दे तावत् लक्षणा स्वीक्रियते, एवं च लक्षणया स्वीकारे यदि समुदायार्थबोधो भवति तर्हि पृथक् समुदायशक्तिः किमर्थम् इति तैः उच्यते। तत्र वैयाकरणानां प्रश्नो भवति यद् राजपुरुषादौ राजशब्दे सम्बन्धे लक्षणा वा सम्बन्धिनी वा लक्षणा, उभयत्रापि लक्षणा स्वीकारे कथं दोषाः इति वैयाकरणैः दोषाः उद्भाव्यन्ते। किञ्च इदानीं वैयाकरणः अथवा पाचकः इत्यादिषु शब्देषु विग्रहः तावत् व्याकरणम् अधीते वेत्ति वा, अथवा पाचकः इत्यत्र पाककर्ता इति एवं विग्रहः क्रियते, तर्हि वृत्तिविग्रहयोः कथं समानार्थकत्वं स्यात्? यतोहि विग्रहे तावत् तिङन्तत्वं दृश्यते, वृत्तौ तावत् कृद्वा कृद्धन्तं वा तद्धितान्तं दृश्यते। तर्हि वृत्ति विग्रहयोः समानार्थकत्वं कथम् इति चेत् तत्र आख्यातं तद्धितकृतोर् यत्किञ्चित् उपदर्शकम् इति कारिकया तस्यापि समाधानं विधीयते। इदानीं प्राप्तोदकः ग्रामः इत्यादिषु उदकशब्दे लक्षणां स्वीकृत्य प्रत्ययानां सन्निहितपदार्थगतस्वार्थबोधकत्व इति उक्तमासीत्। अर्थात् प्राप्तोदक इत्यत्र उदकशब्दे लक्षणां स्वीकृत्य शब्दगतः यः प्रत्ययः सन्निहितपदार्थगतस्वार्थबोधकतं, तत्पार्श्ववर्ती यः शब्दः सन्निहितं यत् पदं ग्रामः इति पदं तद्गत स्वार्थबोधकत्वं प्रत्ययानाम् अस्ति इति प्राप्तोदकः ग्राम इत्यत्र एवं
समाधानम् उक्तमासीत्। तत्र यत्तु इति कथनेन नागेशः तत्र आक्षिपति यत्तु प्रत्ययानां सन्निहितपदार्थगतस्वार्थबोधकत्वव्युत्पत्तिरिति यदुक्तं भवद्भिः तत् न सङ्गच्छति। किमर्थमित्युक्ते तत्र वदति उपकुम्भम् अर्धपिप्पलि इति एतादृशेषु उदाहरणेषु सः नियमः अथवा सा व्युत्पत्तिः व्यभिचरिता भवति। कथमिति चेत् उपकुम्भं नाम कुम्भस्य समीपम्, अर्धपिप्पलि नाम पिप्पल्याः अर्धम् इति अत्र समांशवाची अर्धशब्दः, समीपवाची उप इति निपातः। अत्र कुम्भम् इत्यत्र यः प्रत्ययः अथवा पिप्पली इत्यत्र यः प्रत्ययः तस्य अन्वयः तावत् असन्निहित उप अर्ध एताभ्यां सह उभयत्रापि प्रत्ययस्य सम्बन्धो भवति। सन्निहितपदार्थः सा न मध्ये कुम्भ इति शब्दस्य पिप्पली इति शब्दस्य व्यवहितत्वात् तत्र प्रत्ययगतया संख्या अथवा प्रत्ययगतं यः अर्थः सः तस्य अर्थस्य उपशब्देन सह अर्धशब्देन अन्वयः अत्र इष्यते। भवतां मते यदि प्रत्ययानां सन्निहितपदार्थगतस्वार्थबोधकत्वम् इति उच्यते तर्हि अत्र पदं प्रत्ययसन्निहितं पदं नास्ति, प्रत्ययस्य मध्ये व्यवधानमस्ति। कुम्भशब्दस्य पिप्पलीशब्दस्य च व्यवधानं दृश्यते। तर्हि भवतां मते प्रत्ययानां सन्निहितपदार्थगतस्वार्थबोधकत्वव्युत्पत्तिः इति या व्युत्पत्तिः भवद्भिः उक्ता आसीत् सा व्युत्पत्तिः एतादृशेषु उदाहरणस्थलेषु व्यभिचरिता भवति। अतः एतादृशम् उदाहरणम् एतादृशी व्युत्पत्तिः न वक्तव्या। अस्माकं मते तु मम तु इति कथयति नागेशः प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वं, प्रत्ययानां प्रकृत्यार्थान्वितस्वार्थ एवं च राजपुरुष इत्यत्र पुरुष शब्दोत्तरतरः यः प्रत्ययः तस्य प्रत्ययस्य स्वप्रकृत्यर्थ नाम समुदाय राजपुरुष प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् अस्ति इति कथने तत्र न कापि विप्रतिपत्तिः। अत्र परन्तु भवतां मते सन्निहितपदार्थ प्राप्तोदकः इत्यादिषु स्थलेषु ग्रामः इति बोधयितुम् उदकशब्दे लक्षणा स्वीक्रियते। एवं च उदकशब्दगतः यः प्रत्ययः तस्य अन्वयस्तावत् सन्निहितपदार्थ स्वार्थबोधकत्व इति उक्तमासीत्। इदानीम् एवं स्वीकार्ये तर्हि उपकुम्भम् अर्धपिप्पली इत्यादिषु सन्निहितपदार्थत्वं नास्ति। यतोहि कुम्भम् इत्यत्र पिप्पली इत्यत्र यः प्रत्ययः तस्य अन्वयः उप अर्ध एताभ्यां सह भवति इति कृत्वा तत्र सन्निहितपदार्थः न भवति, असन्निहितपदार्थः भवति। अतः सा व्युत्पत्तिः सर्वत्र चरितार्था न भवति, व्यभिचरिता भवति। अस्माकं मते तु प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति कृत्वा समुदायप्रकृतिः भवति, समुदायेन सह अन्वयः भवति इति कथनेन न कापि उपकुम्भम् अर्धपिप्पली इत्यादिषु अपि समुदायस्य प्रकृतित्वम्, उपकुम्भ इति समुदायस्य प्रकृतित्वम्, अर्धपिप्पली इति समुदायस्य अर्थवत्वम्, एवं च प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति कथनेन समुदाये अन्वयं प्राप्नोति इति कृत्वा न कोऽपि क्लेशः स्यात्। भवतां मते तु क्लेशः एव अस्ति इति कृत्वा एतादृशी व्युत्पत्तिः नाङ्गीकार्या भवति। तदेव वदति मम तु नाम वैयाकरणानां मते तु प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वव्युत्पत्तेः विशिष्टोत्तरमेव अर्थात् समुदायात् विशिष्ट समुदाय शब्दात् उत्तरमेव प्रत्योत्पत्तिर्विशिष्टस्येव प्रकृतित्वं, समुदायस्येव प्रकृति। राजपुरुष इति समुदायस्येव, अर्धपिप्पली इति समुदायस्येव, उपकुम्भ इति समुदायस्येव प्रकृतित्वम् इति कृत्वा न कोऽपि क्लेशः न दोषः इति नागेशः वदति। किञ्च लक्षणा स्वीकृत्येव समुदायार्थबोधो भवति, अतः पृथक् समुदायशक्तिः नाङ्गीकार्या इति उच्यते। वस्तुतः लक्षणा कुत्र अङ्गीक्रियते भवद्भिः? राजपुरुषः इत्यत्र राजशब्दे लक्षणा इति उच्यते। वस्तुतः सा लक्षणा सम्बन्धिनी लक्षणा वा सम्बन्धे वा लक्षणा इति आदौ निर्णयं भवति। तदेव नागेशः वदति किञ्च राजपुरुष इत्यादौ राजपदादेः सम्बन्धिनी सम्बन्धे वा लक्षणा, सम्बन्धिनी लक्षणा भवति वा राजसम्बन्धिनी लक्षणा वा
राजसम्बन्धे लक्षणा वा इति चेत् नाद्यः। राजसम्बन्धिनी लक्षणा इति वक्तुं न शक्यते। किमर्थमित्युक्ते राज्ञः पुरुषः इति विवरणविरोधात्। तत्र यदि राजपुरुष इति समुदाये नाम समासे राजशब्दे राजसम्बन्धिनी लक्षणा इति उच्यते, तर्हि राज्ञः पुरुष इत्यत्र राजपुरुष इत्यस्य यद् विवरणं प्रदर्श्यते राज्ञः पुरुष इति, तेन विवरणेन सह विरोधो भवति। कथम् इति चेत् राज्ञः पुरुष इत्यत्र राज्ञः पुरुषः इति विग्रहस्थले राजसम्बन्धवान् पुरुषः इति बोधः भवति। इदानीं भवद्भिः यदि सम्बन्धिनी लक्षणा उच्यते समासस्थले, तर्हि राजसम्बन्धभिन्नः पुरुषः इति एवम् अर्थबोधः। एवं च समासस्थले राजसम्बन्धभिन्नः पुरुषः इति अर्थबोधः, विग्रहस्थले तावत् राजसम्बन्धवान् पुरुषः इति एवं द्वयोः अर्थभेदः। अर्थात् समासस्थले भिन्नः अर्थः, विग्रहस्थले व्यस्तस्थले भिन्नः अर्थः इति वृत्तिविग्रहयोः समानार्थकत्वं न स्यात्। वस्तुतः वृत्तिविग्रहयोः समानार्थकत्वम् इष्यते, अन्यथा शक्तिनिर्णयो न भवति। अर्थात् विग्रहस्य यः अर्थः स एव अर्थः वृत्तेः अपि स्यात्, नो चेत् शक्तिनिर्णयो भवितुं नार्हति। समासे भिन्ना शक्तिः भवति, विग्रहे भिन्ना शक्तिः चेत् अस्य समासस्य अयं विग्रहः इति वक्तुमेव न शक्यते। अतः वृत्तिविग्रहयोः समानार्थकत्वम् इष्यते। भवतां मते यदि राजशब्दे राजसम्बन्धिनी लक्षणा इति उच्यते, तर्हि राजसम्बन्धभिन्नः पुरुषः इति एवम् अर्थबोधः स्यात्। राज्ञः पुरुषः इत्यत्र तु राजसम्बन्धवान् पुरुषः इति एवम् अर्थबोधो भवति। इति कृत्वा वृत्तिविग्रहयोः समानार्थकत्वम् इष्यते, तच्च सम्बन्धिनी लक्षणायां न सिद्ध्यति इति उच्यते। नान्त्यः, अग्रे गत्वा पुनः वदति नान्त्यः न वा सम्बन्धे लक्षणा इति वक्तुं शक्यते। यदि सम्बन्धे लक्षणा इति उच्यते, तर्हि कथं बोधः स्यात्? राजसम्बन्धरूपः पुरुषः इति एवं राजपुरुष इति समासस्य स्यात्, एवमपि अर्थः नाङ्गीक्रियते। राजसम्बन्धवान् पुरुषः इति एवम् अर्थः स्यात्, परन्तु सम्बन्धस्वीकारे एवम् अर्थः स्यात् इति कृत्वा वृत्तिविग्रहयोः समानार्थकत्वं नोपपद्यते लक्षणायां स्वीकारेपि इति लक्षणा न ज्यायसी पद्धतिः इति वैयाकरणानाम् आशयः। इदानीं ते वदन्ति ननु इदानीं तर्हि किमुच्यते भवद्भिः उच्यते यत् वृत्तिविग्रहयोः समानार्थकत्वं। यदि वृत्तिविग्रहयोः समानार्थकत्वं सर्वत्र इष्यते, तर्हि वैयाकरणः इति पदमस्ति। वैयाकरण इत्यत्र व्याकरणशब्दात् अण् प्रत्यये कृते वैयाकरण इति शब्दः निष्पद्यते। वैयाकरण नाम यः व्याकरणं जानाति, व्याकरणज्ञाता इत्यर्थः। व्याकरणशास्त्रज्ञाता वैयाकरणः इति उच्यते। इदानीं वैयाकरण इत्यत्र कर्तृत्वं भासते, प्रधानतया कर्तृत्वं भासते, आश्रयस्यैव प्राधान्यं तत्र दृश्यते। परन्तु तस्य विग्रहः कथं प्रदर्श्यते भवद्भिः इत्युक्ते व्याकरणम् अधीते इति। अधीते इति तिङन्तं प्रयुज्यते, विग्रहे तिङन्तं प्रयुज्यते। तिङन्ते तावत् प्राधान्यं व्यापारस्य एव भवति। अत्र वृत्तौ तावत् प्राधान्यं कस्य अस्ति इत्युक्ते व्यापाराश्रयस्य कर्तुः प्राधान्यं दृश्यते। विग्रहे तावत् तिङन्तस्य व्याख्यानात्, तिङन्तपदेन व्याख्यानात् तिङन्तपदे तावत् प्राधान्यं व्यापारस्य अस्ति इति कृत्वा अत्र व्यापारमुख्यतया भासते। एवं च तर्हि कथं वृत्तिविग्रहयोः समानार्थकत्वम् इति उच्यते? एतादृशस्थलेषु तु वृत्तिविग्रहयोः समानार्थकत्वं न भासते। पाचकः इति उच्यते, पच धातोः णुबुल् प्रत्यये कृते पाचकः इति पदं निष्पद्यते। इदानीं पाचकः इत्युक्ते पाककर्ता इति, अत्रापि व्यापाराश्रयकर्तुः एव प्राधान्यं दृश्यते। परन्तु तस्य विग्रहः कथं? पचति इति पाचकः, यः पचति सः पाचकः इति। पचति इति तिङन्तेन तत्र विग्रहः प्रदर्श्यते। तर्हि पचति इत्यत्र विग्रहे तिङन्तत्वात्, तिङन्ते तावत् व्यापारस्य प्राधान्यसत्वात् अत्र विग्रहे तावत् व्यापारप्राधान्यं दृश्यते, वृत्तौ तावत् व्यापाराश्रयस्य कर्तुः प्राधान्यं दृश्यते। तर्हि कथं वृत्तिविग्रहे समानार्थकत्वं सम्पन्नम् इति तैः प्रश्नः क्रियते नैयायिकैः। तदेव उच्यते
ननु तर्हि वैयाकरण इत्यस्य व्याकरणम् अधीते इति पाचकः इत्यस्य पचति इति च कथं विग्रह वृत्तिसमानार्थत्व अभावात् वृत्तिविग्रहयोः समानार्थकत्वम् उच्यते। अत्र तु न दृश्यते वृत्तिविग्रहयोः समानार्थकत्वम् इति चेत् तदानीं कारिकाम् उद्धरति नागेशः। इयं कारिका भूषणसारेऽपि दृश्यते। आख्यातं तद्धितकृतोर् यत्किञ्चित् उपदर्शकं गुणप्रधानभावादौ तत्र दृष्टो विपर्ययः इति। सः वदति नागेशः अथवा तत्पूर्ववर्तिभिः आचार्यैः उच्यते आख्यातं तद्धितकृतोर् यत्किञ्चित् उपदर्शकं। तत्र तद्धितान्ते कृदन्ते यत् आख्यातान्तविग्रहः प्रदर्श्यते तत् केवलम् उपदर्शकमात्रं, केवलं उपलक्षणमात्रं, न तावता सम्पूर्णः तिङन्तार्थः तत्र अङ्गीक्रियते। केवलम् अर्थबोधनाय दिग्दर्शनाय तिङन्तपदस्य आख्यातपदस्य व्यवहारः तत्र क्रियते, न तावता तिङन्तप्राधान्यतया तत्र व्यापारप्राधान्यं वक्तव्यमिति। अतः किञ्चित् उपदर्शकमात्रं, किञ्चित् मार्गदर्शकमात्रं तिङन्तपदं, न तावता तदर्थेन तत्र व्यापारस्य प्राधान्यं वक्तव्यम् इति उच्यते। आख्यातं तद्धितकृतोर् यत्किञ्चित् उपदर्शकं गुणप्रधानभावादौ तत्र दृष्टो विपर्ययः। यतोहि तद्धिते कृति वा व्यापाराश्रयस्य प्राधान्यं दृश्यते, अन्यत्र तु व्यापारस्य प्राधान्यं दृश्यते इति कृत्वा एवं विपर्ययः अस्ति इति कृत्वा तद्धितकृतो यत्किञ्चित् अर्थः केवलं सामान्य अर्थबोधकमेव तिङन्तं तत्र, न तावता तिङन्तप्राधान्यं तत्र तद्धितस्थले कृदन्तस्थले उच्यते। तदेव उच्यते तद्धितकृतोर् यत्किञ्चित् अर्थबोधकं विवरणम् आख्यातं तिङन्तम् इति यावत् इति। तेन वृत्तिविग्रहयोः समानार्थकत्वं नास्ति इति वक्तुं न शक्यते। तत्र विवरणविव्रियमाणयोः विशेष्यविशेषणभावविपर्ययो दृश्यते। तत्र विवरणे विव्रियमाणे च, विवरणे नाम तद्धितवृत्तौ अथवा कृद्वृत्तौ तावत् विशेष्यस्य विशेषणस्य प्राधान्यं दृश्यते, विव्रियमाणे च विशेष्यस्य प्राधान्यं दृश्यते इति एवं विपर्ययः भवति इति कृत्वा सः पक्षः केवलं दिग्दर्शकमात्रम् इति उच्यते। कृदन्त तद्धितान्तयोः आश्रयप्राधान्यं, कृदन्ते तद्धिते च आश्रयस्य प्राधान्यं नाम व्यापाराश्रयस्य प्राधान्यं नाम कर्तुः प्राधान्यम् इत्यर्थः। आख्याते च व्यापारस्य प्राधान्यम् इति भिन्नं भिन्नमेव। अतः तत्र यः विग्रहः प्रदर्श्यते केवलं दिङ्दर्शनाय भवति, न तावता तस्य अर्थस्य प्राधान्यम् अस्ति इति वक्तुं शक्यते। इदानीम् अग्रे गत्वा किञ्चित् पुनः अस्मिन् विषये वदति ननु रथन्तरशब्दात् रथिकस्यापि प्रत्ययः किं न स्यात्। ननु रथन्तर इति शब्दः अस्ति। रथन्तरशब्दस्य विग्रहः कथम्? अयं शब्दः तावत् जहत्स्वार्थावृत्तेः उदाहरणतया आदौ अस्माभिः प्रदर्शितम् आसीत्। इदानीं वदति रथन्तर इत्यत्र यदि पृथक् पृथक् शक्तिः अङ्गीक्रियते तर्हि रथन्तरशब्दात् रथेन तरति इति रथन्तरः इति स्यात् इति। एवं च रथन्तर इत्युक्ते रथिकः, यः रथे चरति सः रथिकः इति। एवं प्रत्ययः, एवं प्रत्ययो नाम ज्ञानम्। एवं ज्ञानं किमर्थं न भवति इति चेत् मयैवं तथा न भवति। किमर्थं न भवति इत्युक्ते रूढिर्योगार्थम् अपहरति इति न्यायः। तत्र शब्दविषये प्रवृत्तिः दृश्यते। केचन शब्दाः रूढिशब्दाः, केचन शब्दाः यौगिकशब्दाः, केचन शब्दाः यौगिकरूढिशब्दाः, योगरूढिशब्दाः इति अग्रे शब्दानां चतुष्टयी प्रवृत्तिः प्रदर्श्यते। एवं च यत्र रूढेः प्राधान्यं तत्र योगार्थस्य प्राधान्यं नाङ्गीक्रियते। अतः उच्यते रूढिर्योगार्थम् अपहरति इति। वस्तुतः रथन्तरशब्द अयं रूढिशब्दः। सामभेदे अयं शब्दः रूढ्यर्थे प्रयुज्यते, लोकव्यवहारे तथैव प्रयुज्यते। अतः तत्र योगार्थम् आश्रित्य रथिक इति अर्थं वक्तुं न शक्यते। तदेव उच्यते ननु रथन्तरशब्दात् रथिकस्यापि प्रत्ययः किं न स्यात् इति चेत् मयैवं रूढिर्योगार्थम् अपहरति इति न्यायात्। ननु विशिष्टशक्तिस्वीकारे
पदादिर्विशिष्ट प्रतीतिर्माभूत् समुदाय शक्ति व कमलवत् पुष्प विशेष्य प्रत्येति स्यात् इति चेन्न। इदानीं पुनः कश्चन आक्षेपः, यदि विशिष्ट शक्तिः स्वीक्रियते तर्हि पदादे विशिष्ट प्रतीतिर्माभूत् समुदाय शक्ति व कमलपदवत् पुष्प विशेष प्रत्यय स्यात् इति चेत्, यदि विशिष्ट शक्तिः अंगीक्रियते तर्हि पंकजपदाते विशिष्ट प्रतीतिर्माभूत् समुदाय शक्ति व कमलपदवत् पुष्प विशेष प्रत्यय इति स्यात् इति चेन्न। जहत् स्वार्था तु तत्रैव यत्र रूढिर्विरोधिनी। इतः पूर्वं किम् उक्तं, रथान्तर शब्दे किमर्थं रथिका इति अर्थः नायाति इति चेत्, तत्र रूढि शब्द, रथान्तरः शब्दः रूढि शब्दः, अतः रूढि शब्दो भवति इति कृत्वा रूढि योगार्थम् अपहरति इति कृत्वा तत्र रथिका इति अर्थः नायाति। एवं च रूढि शब्दबलात् तथा उच्यते इति उच्यते। एवं सति तदानीं पुनः तेषाम् आक्षेपः, पंकजशब्दोऽपि रूढिशब्दः, रूढिशब्दात् विशिष्ट प्रतीतिर्माभूत् समुदायशक्ते कमलवत् पुष्प विशेष प्रत्ययः स्यात्, केवलं पुष्प विशेष इति प्रत्ययः स्यात् इति चेन्न। जहत् स्वार्था तु तत्रैव यत्र रूढि विरोधिनी। सर्वत्र जहत् स्वार्था इति नास्ति, यत्र रूढि विरोधिनी अस्ति तत्र स्वार्थं जहति पदानि, यत्र रूढि विरोधिनी नास्ति तत्र स्वार्थं न जहति पदानि। रथान्तर इत्यादिषु तावत् रूढि विरोधिनी अस्ति। यदि रथेन तरति इति रथिक इति अर्थः अंगीक्रियते तर्हि तत्र रूढि विरोधिनी भवति, विरोधी अर्थः स भवति इति कृत्वा तत्र रूढ्यर्थः अंगीक्रियते, यौगिकार्थः नाङ्गीक्रियते। वस्तुतः पंकजशब्दे पंके जात इति कथनेन सः रूढ्यर्थं न विरोधयति। नाम पंकजशब्दस्य पुष्प इति पुष्पम् इति अर्थः अंगीक्रियते चेत् तावता रूढ्यर्थं न विरोधयति। किमर्थम् इत्युक्ते कमलपुष्पं तु पुष्पमेव इति कृत्वा तत्र रूढ्यर्थं न विरोधयति इति कृत्वा तत्र जहत्स्वार्थः इति वक्तुं न शक्यते। रथान्तर इत्यादिषु तु जहत्स्वार्थः, पंकज इति शब्दे तु जहत्स्वार्थः इति वक्तुं न शक्यते। जहत्स्वार्थः तु तत्रैव यत्र रूढि विरोधिनी इत्यभियुक्तोक्तेः। तदेव उच्यते अवयवार्थ सम्मिलित संवलित समुदायार्थे पद्मे शक्ति स्वीकार। तत्र अवयवार्थ पुरस्सरं समुदाय शक्तिः, अवयवार्थः सुतरां न त्यज्यते पंकज इत्यादिषु शब्देषु। रथान्तर इति शब्दे तावत् सुतराम् अवयवार्थः तिरस्क्रियते इति कृत्वा सः शब्दः अथवा तत्पदं रूढिपदम् इति वक्तुं शक्यते। इदं पदं रूढिपदम् इति नास्ति, योगरूढि इति पदम् इति उच्यते। तदेव उच्यते अवयवार्थ सम्मिलित समुदायार्थे पद्मे स्वीकार। अत एव चतुर्विधः शब्दः उक्तः। शब्दस्य प्रवृत्तिं दृष्ट्वा शब्दः चतुर्विधः उक्तः। कथम् इति चेत् रूढः, योगरूढः, यौगिकः, यौगिकरूढश्च इति इतः पूर्वमपि शक्तिनिरूपणावसरे अयं विषयः अस्माभिः प्रतिपादितः आसीत्। तत्र अवयवार्थम् अनपेक्ष्य समुदायार्थ शक्तिमात्रेण अर्थबोधकत्वं रूढत्वं। यत्र अवयवार्थः नापेक्षते केवलं समुदायार्थः अंगीक्रियते तत्र रूढि इति पदं, रथान्तरम् इत्यादिषु। यत्र अवयवार्थ सम्मिलित समुदाय शक्त्यर्थं बोधक शक्त्या अर्थबोधकत्वं योगरूढत्वं। यथा अवयवार्थपुरस्सरं समुदायार्थः यत्र अंगीक्रियते तद् योगरूढम् इति पदं, पंकज इति वक्। यत्र अवयवशक्तिरेव अर्थबोधकत्वं यौगिकत्वं। यत्र केवलम् अवयवशक्तिरेव अंगीक्रियते सः शब्दः यौगिकशब्दः। यथा पाचिका, पाठिका इत्यादिषु तत्र पाककर्ता, पाककर्त्री वा, पाठकर्त्री वा इति यौगिकार्थः एव, प्रकृतिप्रत्ययार्थः एव अंगीक्रियते। यत्र अवयवशक्त्या समुदायशक्त्या च अर्थबोधकत्वम्, अवयवशक्त्यापि बोधः समुदायशक्त्यापि बोधः यत्र भवति तादृशं पदं यौगिकरूढम् इति उच्यते। यथा मण्डपः इति शब्दः अस्ति। मण्डपशब्दे तावत् मण्डं पिबति इति मण्डपानकर्तरि अपि अयं शब्दः प्रयुज्यते। अतः अवयवशक्त्या मण्डपानकर्तरि बोधः, समुदायशक्त्या तावत् मण्डप इति कथनेन गृहविशेष, गृहस्य पुरस्तात् या पीठिका भवति सः मण्डपः, वेदिका भवति सः मण्डपः इति उच्यते। एवं च अत्र समुदायशक्त्या उच्यते। एवं च यत्र अवयवशक्त्या समुदायशक्त्या च अर्थबोधकत्वं तादृशं पदं यौगिकरूढत्वम् इति
एवं विवेकः कर्तव्यः। इससे पहले समास के विषय में ये बात आई कि समास में समुदाय में शक्ति अंगीकार किया जाए अथवा पृथक पृथक शक्ति अंगीकार किया जाए, तो वहां वैयाकरण समुदाय शक्ति के पक्ष में है, पृथक शक्ति समास में नहीं रहता, पृथक पृथक पदों की शक्ति नहीं है। इस विषय में इस पृथक शक्ति को व्यपेक्षा कहा गया है और समुदाय शक्ति को एकार्थी भाव कहा गया है। एकार्थी भाव व्यपेक्षा पक्ष में क्या सब कमियां हैं या क्या दोष है, उसके विषय में अनेक चर्चाएं इससे पहले हमने किया। आज भी उसी क्रम को आगे बढ़ाते हुए विपेक्षा पक्ष का खंडन करेंगे। इससे पहले जो प्राप्तोदक ग्राम इत्यादि में उदक शब्द में लक्षणा करके वहां बोध करने के लिए ग्राम शब्द का जो अर्थ है, उस अर्थ में उदक शब्द में लक्षणा माना गया है। अब इसलिए और एक व्युत्पत्ति दिखाते हैं कि प्रत्ययानाम सन्निहित पदार्थगत स्वार्थबोधकत्व। प्रत्यय का अन्वय कैसे होता है? प्राप्तोदका में जो प्रत्यय है उसका सन्निहित पदार्थ जो ग्राम पदार्थ, उस ग्राम पदार्थगत स्वार्थबोधकत्व, उसके अर्थ को बोधन करता है उदक शब्दगत प्रत्यय, ऐसा माना गया है। पर यह व्युत्पत्ति ठीक नहीं है, क्योंकि उपकुंभम, अर्धपिप्पली इत्यादि उदाहरणों में उपकुंभम में जो प्रत्यय है वो प्रत्यय कुंभ शब्दोत्तर जो प्रत्यय है उसका अन्वय उपशब्द के साथ हो रहा है। अर्धपिप्पली में जो पिप्पली शब्द में जो प्रत्यय है उसका अन्वय अर्ध शब्द के साथ हो रहा है। पर सन्निहित पदार्थ अगर कह देंगे तो यहाँ सन्निहित पदार्थ नहीं है, बीच में पिप्पली और कुंभ शब्द की वहाँ कुंभ का व्यवधान है, तो ऐसे स्थलों में फिर कैसे होगा? तो आपका ये जो व्युत्पत्ति है ये व्यभिचरित हो जाएगा। ममतु, नागेश कहते हैं, ममतु मेरे हिसाब से तो समुदाय में जब प्रत्यय आता है तो समुदाय है उसकी प्रकृति हो जाती है, तो समुदाय में उसका अन्वय हो जाता है, तो उसमें फिर व्यवधान अव्यवधान या सन्निहित असन्निहित की बात ही नहीं आएगी। इसलिए मेरे हिसाब से तो कोई समस्या नहीं है, आपके हिसाब से ये समस्या है। दूसरी बात, राजपुरुषः इत्यादि स्थलों में राज शब्द में लक्षणा आप अंगीकार कर रहे हैं। राज शब्द में किस प्रकार की लक्षणा लेंगे? संबंधिनी लक्षणा लेंगे या संबंध में लक्षणा लेंगे? संबंधी में लक्षणा या संबंध में लक्षणा? अगर संबंधी में लक्षणा लेंगे तो वृत्ति अर्थात समास और विग्रह में समानार्थकत्व नहीं रहेगा, क्योंकि संबंधिनी लक्षणा लेंगे तो अर्थ होगा राज संबंध भिन्न पुरुषः, ये अर्थ होता है, और विग्रह का अर्थ होगा राज संबंधवान पुरुषः, इस प्रकार का। तो विग्रह और व्युत्पत्ति में, समास और विग्रह में, वृत्ति और विग्रह में समानार्थकत्व नहीं हो पा रहा है, जबकि ये न्याय ये शास्त्रीय सिद्धांत है कि वृत्ति और, क्योंकि वृत्ति को बतलाने के लिए ही विग्रह बोला जाता है, तो दोनों का समानार्थकत्व होना आवश्यक है, नहीं तो शक्ति निर्णय नहीं हो सकता। नान्त्य, फिर आगे जाके कहते हैं कि अंत्य में भी नहीं ले सकते आप, अर्थात संबंध में भी लक्षणा नहीं ले सकते। संबंध में लक्षणा लेंगे तो राज संबंध रूप पुरुषः, इस पर जबकि अर्थभूत होना चाहिए राज संबंधवान पुरुषः। संबंध में लक्षणा लेंगे तो स्वरूप संबंध होगा तो राज संबंध रूप पुरुषः, इस प्रकार का अन्वय होने लग जाएगा, इसलिए लक्षणा ग्रहण करना ठीक नहीं। इसमें न्यायिक कहते हैं कि अगर वृत्ति और विग्रह का समानार्थकत्व ग्रहण करते हैं तो वैयाकरण, पाचकः इत्यादि कृत तद्धि स्थल में आप कैसे तिङन्त के साथ विग्रह करते हैं? वैयाकरण का मतलब व्याकरणम अधीते, तो वैयाकरण में यहाँ तो कर्ता का प्राधान्य है, लेकिन व्याकरणम अधीते कहेंगे तो वहाँ तिङन्त पद है, तो तिङन्त पद में व्यापार का प्राधान्य होना चाहिए। पाचकः कहने से कर्ता का प्राधान्य है, पर आप पचती इति पाचक कहेंगे तो तिङन्त विग्रह होने के कारण व्यापार का प्राधान्य होने लगेगा। तो यहाँ कैसे वृत्ति विग्रह का समानार्थकत्व तो नहीं कहते हैं? तो इस विषय में कहते हैं कि भूषण सार में भी ये कारिका को व्याख्यान किया, इस कारिका की व्याख्यान किया गया है, उसमें बोला है कि आख्यातम तद्धित कृतो यत्किंचित उपकारकम यत्किंचित उपदर्शकम, जो तद्धित और कृदंत, तद्धितांत और कृदंत का जो विग्रह दिखाया जाता है तिङन्त पद के साथ, वो केवल उपदर्शक है, केवल मार्गदर्शन है, न उससे तिङन्त का ही तिङन्त प्राधान्य, व्यापार प्राधान्य कहना आवश्यक नहीं है, क्योंकि विग्रह और वृत्ति में वहां विपर्य देखा गया है। कहीं विग्रह में जहां
व्यापार का प्राधान्य दिखाई दे रहा है, वहाँ वृत्ति में वहाँ कर्ता का ही व्यापार आश्रय का प्राधान्य दिखाई दे रहा है, इसलिए वो ग्रहण करना आवश्यक नहीं है। फिर कहते हैं कि रथम तर इत्यादि शब्दों में रथेन तरति, इस अर्थ में रथी का अर्थ का क्यों ग्रहण नहीं होता है? तो बोलते हैं कि रथी का नहीं, क्योंकि वो रूढ़ी शब्द है और रूढ़ी शब्द होने से योगार्थ को वो छोड़ देता है। फिर पंकज शब्द में ऐसा क्यों नहीं होता है? पंकज शब्द से रूढ़ी अर्थ होने के कारण केवल पुष्प विशेष का अर्थ क्यों नहीं होता? तो बोलता नहीं, वहाँ अर्थ वहाँ छोड़ता है जहाँ रूढ़ि विरोधी हो, जहाँ रूढ़ि विरोधी ना हो, वहाँ ऐसा नहीं छोड़ता है। और शब्द की प्रवृत्ति के विषय में 4 प्रकार के शब्द बताए गए हैं, रूढ़, योग रूढ़, यौगिक रूढ़ और योग रूढ़ और यौगिक रूढ़। इसके विषय में हम शक्ति प्रकरण में पहले से व्याख्यान कर चुके हैं। अब आगे जाके व्यपेक्षा पक्ष में और भी कुछ प्रतिपत्तियां हैं, उसका खंडन करके अंतिम में नागेश जो है एकार्थी भाव सिद्धांत का स्थापन करेंगे। धन्यवाद।